यमाङ्गिलोपः इत्यत्र यमां यमि इति यं प्रत्याहारः सूत्रकारैः स्वीकृतः अस्ति। अतः अत्रापि यम् इत्येव प्रत्याहारः स्वीकर्तव्यः, ञम् इति प्रत्याहारः न स्वीकर्तव्यः। ञम् इति प्रत्याहारः अङ्गीक्रियते तर्हि सूत्रकार अनुपदिष्ट प्रत्याहारः नूतनतया अस्माभिः स्वीकर्तव्यः भवति इति किञ्चित् गौरवमस्ति इति किञ्चित् अस्माभिः विचार्यते। स्पष्टं वा? तत्रैव पाठभेदः। क्वचित् पुस्तकेषु ञमन्तेषु इत्यस्ति, क्वचित् पुस्तकेषु यमन्तेषु इत्यस्ति। इदानीं यमन्तेषु इति यस्मिन् पुस्तके पाठः अस्ति तत्र यम् इति पदेन, यम् इति प्रत्याहारेण अन्तस्थवर्णाः अपि अन्तर्भूताः भवन्ति, परन्तु अस्यां कारिकायाम् अन्तस्थवर्णान्तधातुः कोऽपि नास्ति। रमिः, मनिः, गमिः एवं यमिः, हनिः इति धातवः सन्ति। एते सर्वेपि अनुनासिकान्ताः धातवः, अन्तस्थवर्णान्तधातुः कोऽपि नास्ति। अतः यम् इति प्रत्याहारः स्वीक्रियते तर्हि नाम प्रत्याहारे अनुपदिष्टवर्णाः, नाम अनुपदिष्टाः इत्युक्ते सर्वेपि अनुनासिकान्ताः धातवः एव इति कृत्वा अनुनासिकान्तभिन्न अन्तस्थवर्णान्तधातोः उपदेशाभावेन यम् इति प्रत्याहारः व्यर्थः भवति। यम् प्रत्याहारे अन्तस्थवर्णानां ग्रहणं निष्प्रयोजनं भवति। अतः यम् प्रत्याहारः परित्यक्तः, नाम अन्तस्थवर्णान्तस्य धातोः अत्र कारिकायां ग्रहणाभावेन अन्तस्थवर्णादिप्रत्याहारेण कः लाभः इति मत्वा ञमन्तेषु चमकपञ्चमवर्णादि प्रत्याहारः स्वीकृतः। यमिः सः अन्यः धातुः, यमि धातुः अन्यः, यं प्रत्याहारः अन्यः। इदानीम् अत्र उभावपि स्तः। अतः यमिः इति वक्तव्यं, परन्तु प्रत्याहारे यम् इति उच्यते तर्हि अन्तस्थवर्णान्तधातुः अत्र नास्ति इति कृत्वा अन्तस्थवर्णानां प्रत्याहारे ग्रहणं व्यर्थम्। अतः यम् इति प्रत्याहारः एव पर्याप्तः। इदानीं यम् इति उभयमस्ति, कश्चन धातुः कश्चन प्रत्याहारः। यम् धातुः अत्र कारिकायाम् अत्र अस्ति यम उपरमे इति धातुः, यमधातुः, यमधातुः अस्ति। एवं यम् इति प्रत्याहारः अस्ति। यम् इति प्रत्याहारे अनुनासिकवर्णाः एवम् अन्तस्थाश्च वर्तन्ते यम् प्रत्याहारे। इदानीं धातवः कति धातवः सन्ति? यम्, अनन्तरं रम्, मन्, नम्, हन्, गम् इति षड् धातवः सन्ति। इमे षडपि धातवः अन्नासिकान्ताः एव इति कृत्वा अत्र यम् प्रत्याहारेण इमे बोध्याः इति कथनेन लाभः नास्ति। अन्तस्थवर्णस्य अन्तस्थवर्णान्तस्य धातुः अत्र अपाठत्। अतः अत्र अर्थे नाम लाघवं कुत्र अस्ति इत्युक्ते ञम् इति प्रत्याहारः स्वीक्रियते तर्हि अर्थे लाघवम् अस्ति। अन्तस्थवर्णाः अत्र न भवन्ति इति कृत्वा तेषाम् अनन्तर्भावः एव अत्र लाभः। ञम् इति प्रत्याहारः तत्र केवलम् अन्नासिकवर्णाः सन्ति इति कृत्वा तत्र कृतलाघवं वर्तते। एवञ्च कैश्चित् किं चिन्तितम् इत्युक्ते अत्र ञम् इति प्रत्याहारः एव अस्तु इति स्वीकृतम्। परन्तु ञम् इति प्रत्याहारः सूत्रकारैः वार्तिककारैः वा कण्ठतः अपठितः। कः पठितः इत्युक्ते यम् प्रत्याहारः पठितः। हलो यमां विलोपः इत्यत्र यम् प्रत्याहारः प्रसिद्धः अस्ति इति कृत्वा कण्ठतः पठितस्य यम् इत्यस्य अत्र स्वीकारः भवति तर्हि
सूत्रकारमतम् अनुसृतं भवति। साक्षात् पठितप्रत्याहारग्रहणद्वारा ञम् इति प्रत्याहारः पच्यते तर्हि अर्थे लाघवं वर्तते। अन्तस्थावर्णाः अनन्तर्भूताः भवन्ति इति कृत्वा अर्थे लाघवमस्ति, परन्तु तादृशप्रत्याहारः नूतनतया पाणिन्यादिभिः अनुक्तः अङ्गीकर्तव्यः भवति इति क्लेशः। अतः अत्र न्यासे किं कृतं, ञमन्तेषु इति ञम् इति चवकपञ्चमवर्णादि प्रत्याहारः स्वीकृतः। काशिकामूले तावत् यम् इति प्रत्याहारः स्वीकृतः। इदानीं क्वचित् पुस्तकेषु ञमन्तेषु इति चवर्गवर्णादि प्रत्याहारः अस्ति, क्वचित् पुस्तकेषु यमन्तेषु इति अन्तस्थावर्णादि प्रत्याहारः अपि अस्ति। इदानीम् उभयोः किं साधु इत्युक्ते पक्षभेदेन उभयमपि साधु, पक्षभेदेन अन्यतरत् असाधु। पक्षभेदेन न्यासे अयं विचारः नास्ति, अत्र पुस्तकपाठभेदद्वारा अयं विचारः अस्माभिः ज्ञातव्यः भवति। अत्र न्यासे तावत् साक्षात् ञमन्तेषु इति ञम् प्रत्याहारप्रस्तावः कृतः। किमर्थं ञमन्तेषु इति चवर्गादिप्रत्याहारः अत्र स्वीक्रियते इति विवरणं तु नास्ति, तद् अस्माभिः पूरणीयं भवति। इदम् अस्माभिः गतकक्षायां चिन्तितम्। अनन्तरं दहतिस्तथा दुः प्रपूरणे सेचने अयमेव एते धातवः स्पष्टं नाम बुध्यते वा? अनिकः धातुः संशय रहिततया एवं तदेव अग्रे वक्ष्यते। मुक्तसंशयाः इत्यत्र संशय अभावविशिष्टतया इमे धातवः नाम अनिकः भवन्ति। कथं संशय अभावः इत्युक्ते अग्रे वक्ष्यते। एतद्गणस्थः इति एकः प्रकारः। अन्यः प्रकारः कः इत्युक्ते अत्र अन्येषाम् आचार्याणां मतेनापि अथवा प्रकारान्तरेणापि एतेषां धातूनां ईडागमः न भवति। सर्वात्मना आचार्यान्तराणां पक्षे प्रकारान्तरे च इमे धातवः अनिकः भवन्ति संशयं विना।
अन्येषां विषये यत्र ससंशयः वर्तते तत्र इदमुभयं प्रविशति नाम प्रकारान्तरेण इडागमः प्रवर्तते इति एवम् आचार्यान्तरेण इडागमः प्रवर्तते इति एवञ्च अन्येषां धातूनां विषये ससंशयाः नाम धातवः सन्ति इडागमविषये एतेषां तावत् विषये संशयाः न सन्ति अनिकः एव इमे धातवः अग्रे नाम एतत् कथं लभ्यते इत्युक्ते अग्रिमविवरणरीत्या अत्र एवं लभ्यते गणभेदेन अत्र भेदः नास्ति इति कृत्वा अनितः इति तावदत्र पर्याप्तं नास्ति इदमपि योजनीयम् इदं कथं लभ्यते इत्युक्ते अग्रिमव्याख्यानेन लभ्यते प्रथमम् अत्र प्रक्रिया प्रदर्श्यते अष्टानां धातूनां विषये प्रक्रिया कथं भवति इति न्यासे प्रदर्श्यते नाम उभयत्रापि तृच् प्रत्ययः दिह् दुह् तृच् इति वर्तते दिह् तृच् दुह् तृच् दिह् तृ दुह् तृ इति वर्तते इदानीं नाम झलादिप्रत्ययः अस्ति इति कृत्वा पूर्वं दिह् इत्यस्य हकारस्य दादेर्धातुर्गः इत्यनेन घकारादेशः एवं दुह् इत्यत्रापि घोडः इत्यनेन धत्वे प्राप्ते धत्वं बाधित्वा अनेन घातम् उच्यते अनन्तरं झषस्तथोर्धोधः इति धत्वं कस्य इत्युक्ते तृच् प्रत्यये तकारस्य धत्वं तेन दिघ् धृ इति जातम् अनन्तरं झलाद्यष्टि इत्यनेन दिघ् इत्यत्र धकारस्य तकारः जस्त्वेन तेन दिघ् धृ दुग्धृ इति जातं दिग्धृ इति जातम् इदानीं सुभाषिकारेषु कृतेषु नाम गुणे सुभाषिकारेषु कृतेषु दोग्धा इति भवति इत्येते विधयः कर्तव्याः इत्येते विधयः इत्युक्ते अत्र गुणः न तप्तः अस्माभिः गुणः अपि योजनीयः इत्येते विधयः इत्युक्ते नाम एते नाम असाधारणविधयः अन्ये साधारणविधयः इति चिन्तनीयः साधारणविधयः इत्युक्ते गुणः एवं स्वादिकार्याञ्च अत्र मिह् रुह् इत्यनयोः दादित्वं नास्ति इति कृत्वा अपवादसूत्रस्य प्रयुक्तिर्नास्ति अतः उत्सर्गः धकारः प्रवर्तते तावदेव तदेव होडः इति धत्वं पूर्वं धत्वं स्तुत्वं दोढे लोपः झलोपः इति मेढा आरोढ इत्यादि नाम प्रक्रिया अनन्तरं वोढा वाहधातुः एवं दोरावर्णस्य इदम् असाधारणं कार्यं सहि बहोः वोत् अवर्णस्य सहि बहोः अवर्णस्य वोत् भवति सहि बहोः नाम सहुः धातोः अवयवः यः अकारः तस्य स्थाने ओकारः भवति अन्यानि सर्वाणि कार्याणि भवन्ति तेन वोढा इति भवति वोढा कीर्तनं नास्ति खलु
नः नः बन्धने एवं तत्रान्तरे इति तन्त्रान्तरे तन्त्रान्तरे नाम व्याकरणान्तरे अन्यस्मिन् तन्त्रे तदेव काचिकमूलम् एकवारं दृश्यतां तदनन्तरम् अत्र आगच्छामि नाम एते सर्वे धातवः मुक्तसंशयाः अष्टौ इत्युक्तं तर्हि ससंशयाः धातवः कथं कति इति विचारः काशिकायां मूले प्रवृत्तः मुक्तसंशयाः इति किमर्थम् तन्त्रान्तरे चत्वारः अपरे पठ्यन्ते नाम व्याकरणान्तरे एतैः धातुभिः साकम् अन्ये चत्वारः पठ्यन्ते धातवः अङ्कः धातवः के ते इत्युक्ते सहि मुहि रिहि लुहयः सः धातुः मुह धातुः रिह धातुः लिह धातुः एते लुह धातुः एते धातवः ससंशयाः धातवः पूर्वम् अष्टौ नाम अमुक्तसंशयाः एते अमुक्तसंशयाः ससंशयाः धातवः एवं स्वीकुर्मः ते असंशयाः धातवः इमे ससंशयाः धातवः स्वीकुर्मः सामान्यतया कथम् इमे ससंशयाः धातवः इति अग्रे वक्ष्यते तन्त्रान्तरे चत्वारः धातवः अपि अन्तः भवन्ति उच्यते तत्र चतुर्णां मध्ये द्वयोः धात्वोः संशयः केनचित् प्रकारेण अन्ययोः द्वयोः धात्वोः संशयः अन्येन प्रकारेण संशयस्तु उभयत्रापि वर्तते संशये विशेषः उभयोः वर्तते संशयः इति पदे अत्र भेदः प्रदर्श्यते संशयः सन्देहः इति उभयमपि अस्माभिः लोके सामान्यतया पर्यायत्वेन स्वीक्रियते परन्तु अत्र संशये कश्चन नाम विशेषः दीयते विचार्यते इमे चत्वारः धातवः अत्र प्रथमयोः द्वयोः प्रकारान्तरेण द्वितीययोः द्वयोः आचार्यान्तरेण यथासङ्ख्यम् एवं स्वीकर्तव्यम् उत्तमं भवतीभिः सम्यक् ऊहितं नाम पूर्वोक्तस्य स्मरणपूर्वक ऊहः कृतः एवं वा न वा मया एव न इदानीं मया तदा उच्यते इत्युक्ते मया किमर्थम् उच्यते भवतीना ध्वनिं श्रुत्वा एव उच्यते खलु इदानीम् इमे चत्वारः धातवः इमे चत्वारः ससंशयाः धातवः कथं संशयः इति काशिकामूल्ये पश्यामः तत्र कथं द्वौ प्रकारौ इति विचारः अग्रे वक्ष्यते प्रकारान्तरेण कथं द्वौ प्रकारौ इति अग्रे वक्ष्यते तत्र सहेः विकल्पः तकारादौ निरपि रधादौ पठ्यते तेन ससंशयौ सविकल्पौ स्पष्टं भवति इदानीं द्वौ आद्यौ द्वौ धातुः सः धातुः एवं मुः धातुश्च ससंशयौ कथम् अत्र संशयः वर्तते इत्युक्ते विकल्पेन इडागमद्वारा अत्र संशयः वर्तते विकल्पेन इडागमद्वारा अत्र द्वयोः धातोः विषये विकल्पेन इडागमः लभ्यते विकल्पेन इडागमविधानलाभद्वारा अनयोः धात्वोः विषये इडागमविषये संशयो वर्तते प्रकृते इडागमो भवति वा न वा इति संशयो वर्तते आपिशलव्याकरणेन आपिशलिव्याकरणस्य प्रकारान्तरे प्रथमं चत्वारः धातवः ससंशयाः इत्युक्तम् इदं कुत्र उक्तम् आपिशलिव्याकरणे उक्तम् आपिशलिव्याकरणे चत्वारः धातवः हान्तेषु संशयाः भवन्ति इत्युक्तम्
इदानीं तत्र चतुर्णां मध्ये द्वौ विकल्पेन इदं लभेते इति कृत्वा तौ ससंशयौ तौ द्वौ धातु ससंशयौ पुनः अवशिष्टौ यौ द्वौ धातु तौ धातु अन्यत्र क्वचित् अन्यत्र व्याकरणे तौ पठितौ अन्यत्र न पठितौ इति कृत्वा तयोः विषये पुनः पाठे एव संशयः आद्ययोः धात्वोः विकल्पेन इडागमद्वारा संशयः अन्त्ययोः द्वयोः धात्वोः पाठे एव संशयः एवं कस्मिन् गणे न धातुपाठाः अस्माकं बहवः सन्ति केवलं पाणिनीयधातुपाठः नास्ति पाणिनीयधातुपाठं विनापि बहवः धातुपाठाः सन्ति भवन्तः यदि मालवीयधातुवृत्तिं पश्यन्ति तत्र पीठिकायां दीयते प्रायः 50 भिन्नधातुपाठाः तत्र निर्दिष्टाः धातुपाठाः बहवः नाम प्राचीनाः धातुपाठाः यथा व्याकरणानि 50 उपपञ्चाशत् सन्ति इत्युक्ते एवं धातुपाठाः 50 उपपञ्चाशत् भवति तत्र नाम समानमेव बुद्धिः अस्माकं भवेत् किमर्थमित्युक्ते व्याकरणमित्युक्ते पञ्चाङ्गं व्याकरणमिति अस्माभिः बहुवारं चिन्तितं व्याकरणमित्युक्ते केवलं सूत्रपरिगणनमेव नास्ति सूत्रकल्पनमेव व्याकरणं न भवति व्याकरणं नाम धातुपाठ गणपाठ उणादिपाठ एवं लिङ्गानुशासन सूत्रपञ्चकम् इदं सर्वं मिलित्वा व्याकरणं भवति अतः व्याकरणसूत्राणि इत्युक्ते यावत् प्रकाराणि व्याकरणसूत्राणि तावत् प्रकारक धातुपाठाः अपि अवश्यं भवेयुः भवन्ति च एवञ्च इदानीं किं जातं क्वचित् धातुपाठ्येष्वेव इमौ अन्त्यौ द्वौ धातु न पठितौ हान्तेषु अनित्वेन अतः तौ धातु ससंशयौ कथं ससंशयत्वं तत्र इत्युक्ते क्वचित् धातुपाठेषु अलाभादेव संशयः तदेव अत्र न्यासे उच्यते प्रथमं काशिकामूलम् एकवारं पठित्वा तदनन्तरं न्यासे गच्छामः काशिकामूलम् एकवारं पठ्यताम् तत्र सहेः विकल्पः तकारादौ तन्त्रान्तरे चत्वारो परे पठ्यन्ते सहिन्दिः लुभयः तत्र सहेः तकारादौ मुहेरपि रथादौ पठ्यते तेन तौ ससंशयौ सविकल्पौ इतरौ तु धातुषु न पठ्येते कैश्चित् अभ्युपगम्येते इति स्वरूपेणैव ससंशयौ इदं काशिकामूलं मया पठितं काशिकामूलं काशिकामूले अस्ति न दृश्यते वा सर्वे तकारादि प्रत्यये एवं कैश्चित् इदानीं काशिकामूलं पठ्यन्ते कृत्वा इदानीं ज्ञातः पठ्यताम् अस्माभिः अवश्यम् अर्थः सम्यक् बुध्येत तन्त्रान्तरे इति आतिशयि व्याकरणे
ईशसः इत्यादिसूत्रेण तकारादिप्रत्यये परे एतेषां धातूनां विकल्पेन इडागमो भवति। एवं ईशसः इति बहवः धातवः सः धातुः एवं मुभोः प्रकारान्तर मुहुः नास्ति नास्ति मुभोः विषये अग्रे उच्यते। अग्रे उच्यते तदादिभ्यश्च एतेन एवं दर्शयति। एवञ्च अत्र ससंशयो इत्यत्र संशयपदस्य सन्देहमात्रे अर्थः नास्ति। विकल्पेन इडागमः अस्ति इति कृत्वा विकल्पेन इडागमः अस्ति इति अस्माकं निस्संशयं ज्ञानमस्ति, परन्तु एवं विकल्पेन इडागमज्ञानम् अस्ति इति कृत्वा क्वचित् इडागमः अस्ति नास्ति इति अस्माकं मुक्तसंशयत्वं नास्ति, अमुक्तसंशयत्वम् अस्ति। अतः इमो धातु असंशयो इत्युक्तम्। एवं प्रकारेण विकल्पेन इडागमद्वारा अत्र अमुक्तसंशयत्वं लब्धम्। किमर्थम् उक्तम् इत्युक्ते सन्देहपदस्य संशयपदस्य कः अर्थः इत्युक्ते संशयः सन्देहः नाम अर्थः कः इत्युक्ते संशयः सन्देहः नाम सामान्यतया ज्ञानाभावः इत्यर्थः। नाम नाम निश्चयज्ञानाभावः इत्यर्थः। संशयः नाम निश्चयज्ञानाभावः। भ्रमो नाम वा संशयः वा सन्देहो वा सामान्यतया निश्चयज्ञानाभावः। यत्र निश्चयज्ञानं न भवति तत्र अस्माकं सन्देहः भवति, इदं वा तद्वा इति। इदानीम् अत्र निश्चयज्ञान अभावरूपसन्देहः नास्ति। तदेव काशिकामूलम् एकवारं पश्यन्तु। काशिकामूले किमुक्तम्? तेन ससंशयौ सविकल्पौ इत्युक्तम्। तेन तौ तदेव तेन तौ ससंशयौ सविकल्पौ। ससंशयौ सविकल्पौ इत्युक्ते संशयसहितौ इत्यर्थः। ससंशयौ इत्यस्य संशयसहितौ। इदानीं संशयसहितौ इत्युक्ते इदानीम् अत्र एतयोः धात्वः विषये संशयः अस्ति वा? इदानीं विकल्पः इमौ द्वौ धातु कौ इति जानन्ति इति निश्चयस्तु अस्ति अस्माकम्। इमौ नाम सः धातुर्वा मोह धातुर्वा इदानीम् इमौ द्वौ वेक्तौ इति निश्चयः अस्ति वा नास्ति अस्माकं? यदि निश्चयः अस्ति तर्हि ससंशयो इति कथं वक्तुं शक्यते? संशयपदं कदा वक्तव्यं? यत्र निश्चयज्ञानं नास्ति तत्रैव वक्तव्यं। मम संशयः इति कदा उच्यते? यत्र निश्चयो नास्ति तत्र उच्यते। यत्र निश्चयः अस्ति तत्र संशयपदम् उच्यते वा सन्देहपदम् उच्यते वा? नोच्यते। लोकः अस्माकं प्रमाणं। लोके एवं कुर्मः। मम अत्र प्रश्नः अस्ति संशयः अस्ति इत्युक्ते कदा? यत्र निश्चयः न भवति तत्रैव। इदं वा तद्वा इति अन्यतरज्ञान अभावे वा अथवा सर्वात्मना अज्ञाने वा संशयः जायते। इदं वा तद्वा इति अन्यतरज्ञानं यत्र न भवति तत्र संशयः, अथवा अस्य अर्थ एव न ज्ञातः तदापि संशयः।
किं मया कर्तव्यम् इति संशयः। एवञ्च यत्र यत्र निश्चयो नास्ति तत्र संशयः इति स्पष्टम्। इदानीम् अत्र नाम सः मूलधातोः विषये निश्चयो नास्ति वा इत्युक्ते इमौ वेट्को इति निश्चयः अस्ति। इमौ वेट्को इति निश्चयः अस्ति तर्हि ससंशयो इति कथं वक्तुं शक्यते? वेट्को इति निश्चयः अस्ति एव खलु, मुक्तसंशयो इत्येव वक्तव्यम् एतयोः विषयेपि इति अत्र प्रश्नम् उत्थाप्य तस्य समाधानम् अत्र न्याये दीयते। किं दीयते? अत्र संशयपदस्य नाम निश्चयज्ञानाभावः इति एतावान् अर्थः अत्र न स्वीकर्तव्यः। तर्हि कः अर्थः स्वीकर्तव्यः इत्युक्ते विकल्पात्मकेन तौ संशयो। इदानीं वेक्तज्ञानम् एतयोः अस्ति इति ज्ञातम्। इदानीं वेक्तज्ञानमस्ति चेदपि वेक्तज्ञानपुरस्सरम् अत्र नाम निश्चयज्ञानाभावः इति स्वीकर्तव्यम्। वेक्तज्ञानपुरस्सरम् इत्युक्ते वेक्तः इत्युक्ते क्वचित् इडागमः भवति क्वचित् न भवति इत्यर्थः। इदानीं तत्पुरस्कारेण इदानीं कदा भवति कदा न भवति इति कश्चन सन्देहो जायते। तादृशसन्देहं स्वीकृत्य अत्र ससंशयो इति उक्तम् इति। न तु सन्देहात्मकेन इति दर्शयति। इदम् इतोपि किञ्चित् अग्रे तत्र न्यासकारैः विवृतम् एवम्। अनन्तरं पितराविधि नाम पाणिनीयधातुपाठेषु इमो धातुः स्तः परन्तु एवं बहुत्र व्याकरणेषु उपलभ्यन्ते बहुत्र नोपलभ्यन्ते इति कृत्वा यदि स्वरूपेणेव संशयो ससंशयो नाम यदि धातुः वर्तते तदा अयं धातुः सेत्वा अनित्वा इति सन्देहः। धातुः एव नास्ति तर्हि तदा संशयः एव नास्ति। क्वचित् नाम यत्र धातुः नास्ति तस्मिन् पक्षे, यत्र धातुः अस्ति तस्मिन् पक्षे अयम् अनित्वा सेत्वा इति संशयः। एवञ्च उभयोः निश्चयः न ज्ञातः इति कृत्वा इमौ धातुः ससंशयो भवतः, स्वरूपेण ससंशयो भवतः। एवं स्वतः एव एवं वर्तते। अत्र संशयः अत्र सन्देहः इति वस्तुतः कोशं वयं पश्यामः तर्हि संशयः सन्देहः उभयोः पर्यायत्वमेव अङ्गीकृतं, परन्तु संशयोऽपि अत्र सन्देहे वर्तते इति किञ्चित् पार्थक्यं भवतु। तदेव तस्मिन् पक्षे इदानीं विचारः चलति। अतः पूर्वं ससंशयो इत्यस्य नाम वैकल्पिकत्वेन तत्र संशयः अस्ति इति उक्तं पूर्वमेव। तदेव तदवगतं तन्मया अवगतं चन्द्रशेखरगुरूणां विषये उक्तं अवगतं। कोशे तु तथा नास्ति। इदानीम् इतोपि चिन्तनं कर्तव्यम्। इदानीं सन्देहः कथं चन्द्रशेखरगुरुः नाम कथम् उक्तं मया न स्मर्यते, प्रायः उक्तमेव स्यात् परन्तु इदानीं मया न स्मर्यते। इदानीम् अस्माभिः चिन्तनीयं मया तु कोशप्रामाण्येन संशयसन्देहयोः पर्यायत्वं किञ्चित् नाम अङ्गीकृतमिव, परन्तु तैः इदं खण्डितमिति मया मम बुद्धौ नास्ति, मया न स्मर्यते। कस्मिन् नाम प्रकरणे नाम तत् तथा उक्तं అసలు అవతల వాళ్ళకి వస్తున్నా రాదా అన్నది అది సందేహం అన్నారు. సంశయం అంటే
కరెక్ట్గా అర్థం కాలేదు, ప్రాబ్లంగా అర్థం కాలేదు అని అడిగినప్పుడు సంశయం అని చెప్తున్నారు. साधु किमर्थं तथा तैः उक्तं परन्तु तत्र काचित् युक्तिः स्यात् खलु सन्देहः इत्युक्ते तत्र सम्मुच्युपसर्गः, संशयः इत्यत्रापि सम्मुच्युपसर्गः। संशयः इत्यत्र प्रायः शीं धातुः स्यात्, सन्देहः इत्यत्र देहधातुः स्यात्, प्रकृतोक्तः देहधातुः स्यात्। उपसर्गः नाम धात्वर्थस्य भेदकः भवति इति कृत्वा कथं भेदकः भवति इत्यत्र विनिगमकं किमपि नास्ति इति कृत्वा उभयोः पर्यायत्वम् अङ्गीकर्तुं शक्यते। परन्तु गुरूणाम् उक्तस्य नाम कारणं किमिति मया न ज्ञातम्। इदानीं भवतीनां वचसः मया किं ज्ञातम् इत्युक्ते मम भवति तर्हि संशयः, अन्यस्य मदन्यस्य भवति तर्हि सन्देहः इति वक्तव्यमिति। किमर्थं तथा तत्र किं कारणं तैः किमर्थम् उक्तम्? तैः उक्तमपि स्यात्, परन्तु अस्माकं बुद्धौ क्वचित् न बुध्यते, परन्तु अस्माभिः चिन्तनीयम्। इदानीं कोशः क्षणमेकं दृश्यतां, संशयसन्देहयोः विवरणं कथं दत्तमिति। संशयः कथं नाम कृतं, सन्देहः नाम कथं कोशे संशयः। मया पूर्वं दृष्टं, परन्तु पर्यायत्वेन संशयः इत्यस्य सन्देहः इत्येव उक्तं, तद् मया स्मर्यते, पूर्वं दृष्टमेव। परन्तु गुरूणाम् इदं कथनं मया न ज्ञायते अथवा न बुध्यते, न स्मर्यते, अतः मया विशिष्य दत्तं। नाम तत्र कारणं किमुक्तं, व्युत्पत्तिः कापि दत्ता वा? संशयः नाम अयं, सन्देहः नाम अयमिति। संशयः पठन्तु। संशयः उत्तमम् उत्तमम्। अनन्तरम् अर्थः कः? एकं क्षणं क्षम्यतां, मम साधारणादि धर्मस्य ज्ञानं संशयकारणम् इति भाषापरिच्छेदः। एकं क्षणं तदेव नाम भाषापरिच्छेदः इत्युक्ते मुक्तावली। मुक्तावल्यां भाषापरिच्छेदः वर्तते। संशयः तदेव सः संशयः भवेत् यातिः एकत्र अभावभावयोः, एकत्र अभावभावयोः यातिः सः संशयः इत्येवम् उक्तम्। नाम एकत्र अभावभावयोः यातिः, नाम एकस्मिन् विषये अभावात्मकत्वेन भावात्मकत्वेन च या बुद्धिः वर्तते, सा बुद्धिः संशयः इति पदेन उच्यते। तदेव नाम निश्चयज्ञानाभावः इदं वा तद्वा इति यत्र नाम कोटिद्वयम् उपतिष्ठते, तत्र एवम् उपस्थिता बुद्धिः संशयः भवति। शी नाम शयनम् इति अर्थं स्वीकुर्मः। शयनं सम्यक् उपसर्गः तत्र किं करोति, तत्र शयने सन्देहं जनयति। अत्र अस्मिन् पक्षे मया बुद्धिः स्थापनीया वा अथवा पक्षान्तरे भावात्मकपक्षे वा अभावात्मकपक्षे वा बुद्धिः स्थापनीया इति कृत्वा नाम संशयः भवति इति अत्र उक्तं। साधारणादिधर्मस्य ज्ञानं नाम संशयकारणं। साधारणधर्मस्य ज्ञानम् एवं संशयः कुत्र ज्ञायते, कुत्र भवति इत्युक्ते यत्र साधारणधर्ममात्रं बुद्धौ भवति, असाधारणधर्मः बुद्धौ न भवति, तत्र संशयः। बहवः पदार्थाः, बहूनां पदार्थानां साधारणज्ञानम् अस्माकं बुद्धौ अस्ति, असाधारणज्ञानं नास्ति। यावत्पर्यन्तम् असाधारणज्ञानं न भवति तावत्पर्यन्तम् अस्माकं संशयः नापगच्छति। संशयः अपगच्छेत् इत्युक्ते असाधारणज्ञानं भवेत्। असाधारणज्ञानमेव तत्र संशय नाम निवारणे कारणम्।
साधारणेति उभय साधारणः यः धर्मस्य तज्ज्ञानं संशयसाधनं तदेव उभय साधारणः यः यथा उच्चैस्तरत्वं स्थाणुत्वसाधारणं ज्ञात्वा अयं स्थाणुर्वा वा इति सन्दिग्धे कश्चन पुमान् अथवा बालः पुमान् कश्चन बालः सन्दिग्धे कथम् इत्युक्ते उच्चैस्तरः कश्चन पदार्थः दृश्यमानः अस्ति तं दृष्ट्वा अयं स्थाणुः वा पुरुषो वा इति संशयः जातः यथा उच्चैस्तरत्वं स्थाणौ नाम पुरुषे वर्तते स्थाणौ च वर्तते साधारणधर्मः उच्चैस्तरत्वं स्थाणौ वा पुरुषे वा साधारणधर्मः उच्चैस्तरत्वम् इति कृत्वा अयं साधारणधर्मः बालकस्य बुद्धौ प्रविष्टः सन् नाम तत्र विद्यमानः साधारणधर्मः बालकस्य बुद्धौ प्रविष्टः सन् एवं विधं सन्देहं जागर्ति जनयति संशयं जनयति अयं स्थाणुर्वा अथवा पुरुषो वेति इति संशयः यावत्पर्यन्तम् असाधारणज्ञानं न भवति तावत्पर्यन्तम् अयं संशयः तिष्ठति एवञ्च एवम् असाधारणज्ञानं संशयकारणम् क्वचित् असाधारणज्ञानमपि संशयकारणम् एवं यथा शब्दत्वं नित्यानित्यं शब्दे गृहीत्वा शब्दो नित्यः न वेति सन्ति ओहो एवं मया किञ्चित् प्रथमसोपाने उक्तम् अत्र इतोपि अग्रे गतम् नाम असाधारणज्ञानमपि संशयकारणं भवति इत्युक्तम् मया पूर्वं किम् उक्तं साधारणकारणं संशयकारणम् असाधारणकारणं संशयवारकम् इत्युक्तं परन्तु अत्र तथा तस्य खण्डनेन प्रयुज्यते असाधारणकारणमपि संशयकारणं भवति असाधारणकारणं कथं संशयकारणम् इति अत्र नैयायिकः दृष्टान्तः दत्तः यथा शब्दत्वं नित्यानित्य व्यावृत्तं शब्दे गृहीत्वा शब्दो नित्यः न वेति सन्दिग्धे शब्दः नित्यः वा न वा इति कश्चन सन्देहः शब्दत्वं कीदृशं नित्यानित्य व्यावृत्तं नाम शब्दे नित्यत्वं वर्तते अनित्यत्वं च वर्तते साधारणधर्मः असाधारणधर्मः च नाम उभयोः सत्त्वात् पुनः अत्र न्यायविचारः अस्ति वयम् अत्र इदानीं न प्रविशामः पुनः अत्र विचारः कर्तव्यः भवतु एवञ्च प्रकृते संशयपदस्य इदं निर्वचनम् इदानीं सन्देहे गच्छामः सन्देहे किं दत्तं सन्देहे कृतवन्तो अस्ति वा कुतश्चित् कुत्र वयं गताः संशयपदस्य अर्थः दृष्टः इदानीं सन्देहः संशयपदाన్ని पदार्थంలాగా తీసుకొని ఎక్స్ప్లెయిన్ చేస్తారు ओहो अत्र सन्देहपदस्य किं दत्तं एकधार्मिक विरुद्ध भावाभावप्रकारकं ज्ञानं तदेव विवरणं किञ्चित् अन्यथा कृतम् एकधार्मिक विरुद्ध भावाभावप्रकारकं ज्ञानं सन्देहः इत्युक्ते तत्र तात्पर्यायः विचिकित्सा संशयः द्वापरः इति उक्तं विचिकित्सा संशयः इति सन्देहपदस्य पर्यायत्वम् उक्तम् एकधार्मिक विरुद्ध भावाभावप्रकारकं ज्ञानमित्यनेन पूर्वोक्तः अर्थः एव उक्तः नूतनतया किमपि अत्र नोक्तम् एवञ्च कोशप्रामाण्येन संशयः सन्देहः एकः इति वक्तुं शक्नुमः समित्युपसर्गः देहधातुः घञ्प्रत्ययः सन्देहः इति सिद्धम् इदानीं देह उपचये इति धातुः तत्र शीं स्वप्ने इति धातुः उभयत्रापि अन्यार्थकः धातुः वर्तते परन्तु उभयत्रापि समित् उपसर्गः एकमेव अर्थं बोधयति नाम एकविधमेव अर्थं बोधयति कोशप्रामाण्येन नाम व्यक्तिभेदेन अस्य अर्थभेदः नास्ति इति भासते परन्तु गुरुभिः तथा उक्तमित्युक्ते गुरूणां कथनस्य किञ्चित् कारणं वयं न जानीमः एवञ्च अत्र काशिकामूले संशयपदमात्रं प्रयुक्तं
परन्तु न्यासे तावत् संशयपदस्य सन्देहः इत्यर्थः उक्तः, परन्तु संशये प्रकारभेदः दर्शितः। स्वरूपेण सन्देहत्वं क्वचित् स्वीकृतं, वैकल्पिकत्वेन किञ्चित् नाम प्रकारभेदः, संशये कश्चन प्रकारः प्रदर्शितः। एतत् न्यायरीत्या एवम् एवं धातुषपाठादि इत्युक्ते पाणिनीय धातुपाठादिषु पाठो नास्ति, आतिशल्यादि धातुपाठेषु वर्तते, नाम तैः अङ्गीकृतम्। एवञ्च क्वचित् नास्ति क्वचित् अस्ति इति कृत्वा इदानीम् उभयोः स्थितिः जाता। इदानीं लब्धा अयं धातुः स्वीकर्तव्यो वा न वा। एवञ्च ततः अन्यः विचारः। ततश्च एकं एवम् अत्र रेहधातुः लोहधातुः इत्युक्तम्। इदानीं तयोः धात्वोः अर्थः उच्यते, तयोः तत्सम्बन्धी एव अयं विचारः। इदानीं रेहधातोः लोहधातोश्च पाणिनीयधातुपाठे पाठः नास्ति इत्युक्तम्, आतिशल्यादिव्याकरणे अर्थः पाठः अस्ति इत्युक्तं। यदि पाठः अस्ति तर्हि तयोः धात्वोः अर्थः कः न ज्ञायते। यदि पाणिनीयधातुपाठे अस्ति तर्हि अभिमतेनाधिकृत अर्थद्वारा वयं ज्ञातुं शक्नुमः। इदानीम् आतिशलीयव्याकरणधातुपाठे प्रति तयोः धात्वोः अर्थः कः इत्युक्ते अर्थः अत्र उच्यते। तयोश्च एकः हिंसायां वर्तमानः रेहधातुः हिंसार्थकः अभ्युपगम्यते, अङ्गीक्रियते, हिंसार्थकत्वेन रेहधातुः अङ्गीक्रियते। अपरस्तु गाढ्ये, गाढ्यं नाम लिप्सत्वम् इति वर्तते। लिप्सा न गाढ्ये इत्युक्तं लिप्सा नाम लिप्सत्वे इति वर्तते। लिप्सा नाम लब्धुमिच्छा लिप्सा। प्रतिष्ठा लिप्सयोः ग्रन्थे च इति धातुपाठे वर्तते। प्रतिष्ठायां लिप्सायाम् एवं गन्धे चास्ति धातुधातुः प्रयुज्यते। तदर्थकः अयं लोहधातुरपि नाम तस्तेषु अर्थे प्रयुज्यते। एतावता विवरणेन हान्तधातूनां विषये विचारः कृतः। आहत्य 12 धातवः उक्ताः। 12 धातुषु 8 नाम विना संशयम् अनितौ अनितः, 4 संशयपूर्वकम् अनितः। तत्र संशये पुनः द्वयोः धात्वोः एकः प्रकारः, अन्ययोः धात्वोः अन्यः प्रकारः इति न्यासभेदेन काशिकाभेदेन च अस्माभिः दृष्टम्। अनन्तरं घान्तधातवः अत्र उच्यन्ते। घान्तधातवः एवं ಈ ಸಂದೇಹ ಸಂಶಯ ಸಂದೇಹಸ್ತು ಭೇದಃ ಉಕ್ತೌ ತದನುಕ್ತೌ ಚ ಸಂಶಯಃ। कुत्र उक्तमिदम्? आपकी डिक्षनरीలో ఇచ్చారు। उत्तमं, पुनः उच्यतां सा पङ्क्तिः। संदेहस्तु भेदः उक्तौ तदनुक्तौ च संशयः। संदेहस्तु भेदः उक्तो वा न भेदः वा भेदः वा? भेदः। संदेहस्तु भेदः उक्तो। भेदोक्तौ अన్నారు। भेदः उक्तौ इति न वक्तव्यं, भेदोक्तौ इति वक्तव्यं। संदेहस्तु भेदोक्तौ संदेहस्तु भेदोक्तौ तदनुक्तौ च संशयः। यत्र भेदः वर्तते तत्र सन्देहः, यत्र अभेदः वर्तते तत्र संशयः इति स्वीकर्तव्यम् इति आप्ते महोदयैः उक्तम्। इदमेव अस्माकं नाम गुरूणामपि अभिप्रायः स्यात्, नाम चिन्तनं स्यात्। परन्तु इदं यत्र भेदः नाम कः इति इतोपि चिन्तनीयं। कश्चन उपायः प्राप्तः, चिन्तने दिक् प्राप्ता, इतोपि नाम अस्यां विषये अस्माभिः चिन्तनीयम्। उत्तमम्। एतद् आप्ते डिक्षनरी किञ्चित् नाम
प्रमाणभूतः एव कोशः वर्तते अस्माभिः अरे तत्र without regarding the figure of speech in which the close resemblance between two objects leads to one of them being mistaken for the other. अरे सन्देहस्तु भेदोक्तौ तदेव नाम यत्र द्वयोः पदार्थयोः विषये भ्रमः सः सन्देहः एकत्रैव पदार्थे यत्र नाम संशयः वर्तते सः संशयः नाम अनिश्चयः एवं स्वीकुर्मः यत्र द्वयोः पदार्थयोः विषये नाम निश्चयज्ञानं नास्ति सः सन्देहः यत्र एकस्मिन् पदार्थे एव अनिश्चयः अस्ति सः सन्देहः एवं नाम भवतीभिः आङ्ग्लसंस्कृतपठनमाध्यमेन मया एवम् उक्तम् अत्र अवगमने आङ्ग्लमपि कारणं संस्कृतमपि कारणं न केवलम् आङ्ग्लं नापि केवलं संस्कृतं परन्तु अयं सिद्धान्तः नास्ति इतोपि चिन्तनीयम् इदं कुत्र लभ्यते प्रायः अलङ्कारशास्त्रे नाम अस्य विषये विचारः भवति बुद्धिः नाम तदपि बुद्ध्वा एवम् उक्तं स्यात् परन्तु इतोपि चिन्तनीयम् अलङ्कारशास्त्रे महान् विचारः प्रयुक्तः वैयाकरणः एव अंशः तैरपि स्वीकृतः परन्तु वैयाकरणम् अंशमपि स्वीकृत्य तैः महता विस्तरेण व्याख्यातः नाम अलङ्कारशास्त्रे बहवः पदार्थाः तत्र व्याख्याताः एकः पदार्थः अस्माभिः समासप्रकरणं पूर्वं पठितं परन्तु मम वस्तुतः तत्र सन्तृप्तिर्नास्ति पाठने सन्तृप्तिरस्ति परन्तु समासपाठः यावत्पर्यन्तम् अस्माभिः कुवलयानन्द ग्रन्थ सह नाम ग्रन्थैः सह न पठ्यते तावत्पर्यन्तं सः अपूर्णः एव पाठः मया तावत् नाम केवलं व्याकरणपाठः तदा पाठितः सर्वात्मना व्याकरणपाठः परन्तु सः पूर्णः पाठः नास्ति समासज्ञानाय यावत् व्याकरणम् अपेक्षते तावदेव साहित्यं मीमांसा च अपेक्षते पुनः एकवारं कदाचित् भगवान् भाग्यं दद्यात् तर्हि वयं पठेम तदा व्याकरणेन साकं नाम मीमांसां नाम साहित्यं च संयोज्य पठेम तदा एव नाम सामासिक एवम् कुवलयानन्दः इति नाम अलङ्कारविचारणार्थं नाम प्राथमिकः ग्रन्थः एवम् अलङ्कारविचारणार्थं विद्यमानाः ग्रन्थाः सर्वेपि अस्माभिः पठनीयाः केवलं व्याकरणविचाराः समासज्ञानाय अपूर्णाः भवन्ति तद्धितज्ञानं व्याकरणाधीनं सनादिज्ञानं प्रायः व्याकरणाधीनं कृज्ञानं च व्याकरणाधीनं परन्तु समासज्ञानं व्याकरणाधीनं नास्ति केवलं व्याकरणाधीनं न भवति समासज्ञानं वाक्यज्ञानम् एवं समासज्ञानं पदपदान्तराणां नाम पदपदयोः सम्बन्धज्ञानं च केवलं व्याकरणाधीनं न भवति नाम कृज्ज्ञानं व्याकरणाधीनं तथितज्ञानं व्याकरणाधीनं तत्र अस्माकं संशयः नास्ति सर्वेपि नाम इदमेव सूत्रं स्वीकृत्य वदेयुः परन्तु वाक्ये सम्बन्धः तथा नास्ति समासे पदानां नाम मेलनविषये तथा नास्ति केवलं व्याकरणं सर्वात्मना सङ्कुचितं भवति अस्माभिः नाम अन्ये च पठनीयाः तत्पुरस्सरं पुनः व्याकरणसूत्राणि पठनीयानि तत्र मम इच्छा अस्ति परन्तु भगवान् तस्मिन् क्रमे मां क्वचित् वा नियोजयेत् మాకు మీరు గైడ్ చేయాలని చెప్పేసి అప్పుడు ఆపారు ఇప్పుడు మాకు నేర్పించారు वस्तुतः यः अस्मिन्नेव कर्मणि आजीवनं भवति सः भवति पाठयति चेत् अत्युत्तमम् इदानीं मम बहुत्र बुद्धिः गच्छति अतः अहम् ऐदं प्रारम्भेन पाठयामि तर्हि मम पाठनं तावत् सौष्ठवं न भजते तदेव इदानीं गैडेन्स् इत्युक्ते कः गैडेन्स् दद्यात्
అది చేయి పట్టుకుని ఒక 2 అడుగులు నడిపించడమే గైడెన్స్. మిగిలిన అడుగులు వెంటే వేయాలి. స్వయం తీర్త్వా పరాంస్తారయేతి ఇది అస్మాకం సిద్ధాంతः अस्ति. అలా కాదండి. अतः मम पठने अत्यन्तम् इच्छा अस्ति, पाठने च इच्छा अस्ति, परन्तु मम पाठनेन भवन्तः क्वचित् अपूर्णाः भविष्यन्ति. भवन्तः अपि सपूर्णाः भवेयुः इत्युक्ते यः अस्मिन् कर्मणि सर्वदा वर्तते सः नाम वदति तर्हि भवतामपि पूर्णत्वं भवति. इदानीम् अहमपि अपूर्णः, भवन्तः अपि अपूर्णाः इत्युक्ते उभयोः अपूर्वयोः मेलनेन पूर्णत्वं न भवति. उभयोः अपूर्वयोः उभयोः अपूर्णयोः नाम कथं नाम गुणनेन पूर्णत्वं भवति, मेलनेन पूर्णत्वं न भवति. मम आशयः ज्ञातः वा? మైనస్ వస్తే ఎప్పటికీ ఉండదు కదండి పూర్ణ జ్ఞానం. यः अस्मिन् क्रमे वर्तते अत्रैव महान्तं कालं नाम यापितवान् अस्ति तादृशः अपूर्णः इति वयं वक्तुं शक्नुमः. अस्माकमपेक्षया सः कञ्चित् अधिकं कालं तत्र यापितवान् इति कृत्वा तस्य अस्मदपेक्षया पूर्णत्वं तु भवति. इदानीं वस्तुतः मया साहित्यं पठितं, परन्तु पाठनसामर्थ्यं तु तत्र नास्ति. कदापि न पाठितं, कदापि न पाठितं. मीमांसायामपि सा एव स्थितिः, कदापि न पाठितं. व्याकरणे औपचारिकपाठनं नास्ति चेत् अनौपचारिकपाठनं तु आसीत्. औपचारिकपाठनं तद् अनौपचारिकपाठनं तु अस्ति, औपचारिकपाठनं नास्ति व्याकरणे. इदानीं प्रथमम् अस्माकं पाठन अनन्तरमेव व्योमा मध्ये पाठः जातः. परन्तु औपचारिकत्वेन भवतामेव पाठः इति वक्तव्यं, अनौपचारिकत्वेन मया व्याकरणपाठनं तु बहु पूर्वमेव कृतं, बहु पूर्वं कृतं. परन्तु औपचारिकरीत्या पाठनं कुत्रापि नास्ति, अग्रेपि प्रायः न भविष्यति इत्येव अहम् आशास्मि. अनौपचारिकपाठस्तु भवतु. वयम् अन्यत्र विमार्गे प्रविशामः, तदेव अन्यत्र विमार्गे प्रविशामः, प्रकृतवान् स्मः. भगवान् अनुग्रहं दद्यात्. पुनः अलङ्कारशास्त्रसहकारेण मीमांसाशास्त्रसहकारेण च भवन्तः अहं च पाठने अवगमने च अवसरं प्राप्नुयामः इति आशास्महे. तदेव भवतु. अत्र धान्तविषये विचारः महान् अस्ति, विशिष्य बुधधातुविषये एवं शुद्धधातुविषये च महान् विचारः अस्ति. अस्माभिः इतोपि सम्यक् तत्र विचाराः न सन्ति. तत्र सामान्यतया केवलं प्रक्रिया चलति तावदेव. अग्रे धान्तधातूनां विषये नाम विचारः अस्ति, तत्र उत्तमः विचारः अस्ति, तत्र वयं कुर्यामः, विचारं कुर्यामः. भवतु वयम् अग्रिमकक्षायां मेलिष्यामः. केषामपि प्रश्नः अस्ति तर्हि प्रष्टुं शक्यते. उभयमपि. एते सर्वेपि सर्वदा कार्यरताः भवन्ति, अतः तैः पठितमित्येव भवन्तः विभावयन्तु. एते प्रतिदिनम् अस्मदपेक्षया नाम घण्टाः यावत् व्याकरणं पठन्ति, अतः एते पठितपूर्वाः इत्येव भवन्तः विभावयन्तु. भवतु
तदेव अहं वदामि सर्वेपि पठितपूर्वाः इति कृत्वा सर्वेपि चिन्तने भागग्राहिणः सन्ति एवं खलु अन्यथा अवगमने एव तेषां श्रमः नश्येत् चिन्तने भागग्राहित्वं कथं वा भवेत् यः अवगमने क्लेशं नानुभवति सः चिन्तने सोत्साहं प्रविशति एवं खलु मम अन्यत् कारकप्रकरणं समासप्रकरणं प्रचलति अन्यासां कक्षायां तत्र एतादृशरीत्या अरुन्धतीनक्षत्रदर्शनं न भवति तत्र बेसिक् स्टेज् मध्ये एव अस्ति तत्र पाठनं तत्र किञ्चित् अधिकमेव अस्ति तदर्थम् अस्माकं पाठः केवलं मूलपठनमात्रेण सीमितः नास्ति अस्माकं चिन्तनं वा अध्ययनं वा किमपि सर्वतो गत्वा अन्तः भूत्वा किमत्र अस्ति इति मन्थनपुरस्सरं चिन्तनं तावदेव अतः अत्र अस्माकं ग्रन्थाः सहकारिणः भवेयुः इति अस्माकम् इच्छा विषयागमने ग्रन्थाः साहायिकाः तावदेव इदानीं वयं ग्रन्थान् अत्र न पठामः ग्रन्थान् प्रतिपङ्क्ति पश्यामश्चेदपि अस्माकं लक्ष्यं प्रतिपङ्क्तिग्रन्थपठनं नास्ति अत्र विषयः कः इति बोधः एव तावदेव अस्माकं बुद्ध्यनुगुणं वयम् एवं चिन्तनं कुर्मः ఇవి ప్రకటన కూడా చేసుకుంటున్నామండి ఇప్పుడు టెంపరీగా బ్రేక్ వచ్చింది గ్రంథ ప్రకటన చూసుకుంటున్నాం సాయంత్రం 4 గంటలకి ఇంగ్లీష్ ప్రకటన శ్రీనివాసరావు గారు గైడ్ చేస్తున్నారు अस्तु तर्हि वयम् अग्रिमकक्षायां मण्डलवासरे मेलिष्यामः అయితే రాకు ఇడ్లీ పెట్టినా నీకు అది మళ్ళీ ఏడుస్తుంది బాబు ఇస్తున్నాయి ఏమైంది అమ్మేమండి ఇది తిన్నా లేదా అది తిన్నా లేదా రావా నగిరి రావా నువ్వు వస్తావా దగ్గరికి వచ్చేస్తావా మూతి కొడుకున్నా లేదా మూతి కొడుకురా మూతి కొడుకురా రాను అంటే ఎట్లాగా మూతి కొడుకు